नमस्ते अस्मायुधाय अनाथराय दृष्टवे वाभ्यामतदेन बाहुभ्यां तमदन्मने परिदेदन्वरोहेति रश्मात् विश्वतः अथो यजुस्तवारे अस्मद्विधेहिनम्ब नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय एवं महादेवाय नमः नमो हिरण्यवाहवे नान्ये घ्राग्रपतये नमो नमः वृक्षेभ्यो पशूनांपतये नमो नमः सस्मिञ्जराय द्विजेवदेवधेनांपतये नमो नमः वृताय व्याधिवेन्नानांपतये नमो नमः हरिकेशाय वीसरे पुष्टानांपतये नमो नमः भवस्य इत्येजगदांपतये नमो नमः रुद्राय क्षेत्रानांपतये नमो नमः सूताय हत्याय वनानांपतये नमो नमः रोहिताय स्वपतये वृक्षानांपतये नमो नमः मन्त्रिणेवाय कक्षानांपतये नमो नमः भवन्तये वसुताय औषधीनांपतये नमो नमः कुञ्जैर्घोषाय कर्तयते तत्तेनांपतये नमो नमः पुत्रवेदाय भावते तत्त्वानांपतये नमः नमः सहमानाय व्याधिनांपतये नमो नमः कगुहाय शङ्किरे सेनानांपतये नमो नमः लङ्किनविशुद्धपतये नमस्काराणांपतये नमो नमः वञ्चदेव विवञ्चते हस्तायुनांपतये नमो नमः निजरमेव जलायारण्यानांपतये नमो नमः स्तुताभ्यो जिगागुभ्यो पुष्पदांपतये नमो नमः श्रीमद्भ्यो नक्कम्भ्यर्भुतवृन्दानांपतये नमो नमः पुष्पीशिरे गिरिजाय गुरुञ्जानांपतये नमो नमः विष्णुभ्यो धन्वाभ्यो नमो नमः आगन्वानेभ्यः प्रतिदलानेभ्यो नमो नमः आदित्यभ्यो विसृजभ्यो नमो नमः अस्यभ्यो विद्यभ्यो नमो नमः आसीनेभ्यः शयानेभ्यो नमो नमः स्वपतिभ्यो जाग्रतभ्यो नमो नमः तिष्ठद्भ्यो दावभ्यो नमो नमः तवाभ्यः समापतिभ्यो नमो नमः अश्वेभ्यो अश्वपतिभ्यो नमः नमः व्याधिभ्यो विद्यभ्यो नमो नमः मृगणाभ्यो कुम्भकेभ्यो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यो नमो नमः व्रातेभ्यो व्रातपतिभ्यो नमो नमः गणेभ्यो गणपतिभ्यो नमो नमः विरूपेभ्यो विश्वरूपेभ्यो नमो नमः महद्भ्यः क्षुल्लकेभ्यो नमो नमः रतिभ्यो रथेभ्यो नमो नमः रथेभ्यः रथपतिभ्यो नमो नमः सेनाभ्यः सेनानिभ्यो नमो नमः शुक्रभ्यः सङ्ग्रहेतुभ्यो नमो नमः